युयुधे संयुगे तत्र रथानां परिवारितः। अन्ये च तत्रायुतसो रथानागहयैर्वृताः। युयुधुः संयुगे देव्या सह तत्र महाशुराः। कोटिकोटि सहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः। तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे दिव्या खड्गैः परशुपट्टिशैः। केचिच्च चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे। देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः। सापि देवी ततास्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी। अनायस्तानना देवी स्तूयमानासुरर्षिभिः। मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरे। सोऽपि क्रुद्धोद्धतशटो दिव्यावाहनकेसरे।